जवारस्य कंचलगोत्रोद्भवस्य पूर्णचन्द्रावनावधेस्य लक्ष्मीप्रकाशमनावधेवत्य हरिकृष्णनावधेस्य श्रावणीनावधेवत्य गगनकृष्णनावधेस्य रेवांशे कृष्णनावधेस्य क्षेमस्थैर्यधैर्यविजयाभयोरोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ अश्चरोजमानदोजवारस्य कनकबालगोत्रोद्भवस्य अजयगुप्तनावधेस्य लक्ष्मीकुमारनावधेवत्य साकुटुम्बार क्षेमस्थैर्यधैर्यविजय अभयायुरारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ देवचट्टगोत्रोद्भवस्य कुन्दामहेन्द्रनावधेस्य जलजानावधेस्य दत्तसायिनावधेस्य क्षेमस्थैर्यधैर्यविजय अभयायुरारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ देवचट्टगोत्रोद्भवस्य नागवरप्रसादरावनावधेस्य उषाराणनावधेवत्य साकुटुम्बार क्षेमस्थैर्यधैर्य विजयाभयारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ अष्टरोजमानदोजमानस्य विप्पलगोत्रोद्भवस्य क्रान्तिकुमारनावधेस्य सरितानावधेवत्य सायिसुभाषनावधेस्य दिव्याञ्जलिनावधेवत्य साकुटुम्बार क्षेमस्थैर्यधैर्यविजयाभयारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ अष्टरोजमानदोजमानस्य इक्ष्वाकुलगोत्रोद्भवस्य काजारविकुमारनावधेस्य सुजातनावधेवत्य दातृलगतनावधेवत्य दातृनन्वजानावधेवत्य क्षेमस्थैर्यधैर्यविजय अभयायुरारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ अष्टरोजमानदोजमानस्य उल्लोटगोत्रोद्भवस्य प्रसादनावधेस्य नागवरनावधेवत्य साकुटुम्बार क्षेमस्थैर्यधैर्यविजय अभयायुरारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ वैनोलगोत्रोद्भवस्य सत्यनारायणनावधेस्य अजितानावधेवत्य साकुटुम्बार अष्टरोजमानदोजमानस्य आदिवेलगोत्रोद्भवस्य काळेश्वररावनावधेस्य लक्ष्मीनावधेवत्य साकुटुम्बार विप्पलगोत्रस्य साम्बशिवरावनावधेस्य नागवाणीनावधेवत्य फणितवनिश्री बालज्योतिनावधेवत्य शीघ्रमेव सत्वर उन्नत उद्योगप्राप्त्यर्थ अष्टरोजमानदोजमानस्य जनुकुलगोत्रोद्भवस्य यशवन्तनावधेस्य षण्मुखसिन्धुजनावधेवत्य क्षेमस्थैर्यधैर्यविजयाभयारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ अष्टरोजमानदोजमानस्य चट्नेलगोत्रोद्भवस्य सङ्गैनावधेस्य शान्तिनावधेवत्य साकुटुम्बार अष्टरोजमानदोजमानस्य भूतकोलगोत्रोद्भवस्य कृष्णारेड्डिनावधेस्य पद्मावतीनावधेवत्य साकुटुम्बार क्षेमस्थैर्यधैर्यविजयाभयारोग्यैश्वर्याभि मनाभीष्टावरदित्यर्थ कमण्डलमाजगोत्रोद्भवस्य पोट्लपल्लि श्रीनिवासरावनावधेस्य नागमननावधेवत्य साकुटुम्बार श्रीमल्लगोत्रोद्भवस्य गुञ्जजमलैनावधेस्य दुर्गानावधेवत्य साकुटुम्बार क्षेमल्लगोत्रस्य बालाङ्गैनावधेस्य दुर्सानम्मनावधेवत्य साकुटुम्बार कमण्डलमाजगोत्रस्य काटिनीरामप्रसादनावधेस्य राधारुक्मिणीनावधेवत्य साकुटुम्बार कमण्डलमाजगोत्रस्य नागोलगोवर्धनरावनावधेस्य विजयकुमारनावधेवत्य साकुटुम्बार कमलमाजगोत्रस्य नागोल वेङ्कटेश्वररावनावधेस्य कृष्णकुमारनावधेवत्य साकुटुम्बार गुडिबालगोत्रस्य पिडपत्तराजगोपालरेड्डिनावधेस्य ज्योतिनावधेवत्य साकुटुम्बार पुट्नालगोत्रस्य सेलव सत्यनारायणरेड्डिनावधेस्य सरस्वतीनावधेवत्य साकुटुम्बार शिवलेलगोत्रस्य श्रीनिवासरेड्डिनावधेस्य कृष्णकुमारनावधेवत्य साकुटुम्बार पद्मनेलगोत्रस्य जट्टिमाधवरावनावधेस्य रुक्मिणीनावधेवत्य साकुटुम्बार अष्टरोजमानस्य मन्निलगोत्रस्य भिन्नबोयिन वेङ्कटगोपीनाथनावधेस्य माधवेनावधेवत्य साकुटुम्बार बलिचट्टगोत्रस्य वेङ्कटभास्करकुमारनावधेस्य बिन्दुमाधवेनावधेवत्य साकुटुम्बार देवचट्टगोत्रस्य कुन्दा हरिवावनावधेस्य लतादेविनावधेवत्य साकुटुम्बार पैडिपालगोत्रस्य पाशवनरसिंहनावधेस्य कोडेश्वरम्मनावधेवत्य साकुटुम्बार अष्टरोजमानस्य परमशवसगोत्रस्य समुद्रालकृष्णकान्तनावधेस्य नव्यानावधेवत्य साकुटुम्बार पिण्डकुलगोत्रस्य श्रीधरालनागराजनावधेस्य मौनिकानावधेवत्य साकुटुम्बार मातान्तकुलगोत्रस्य वेमुलपल्लरामकृष्णारवनावधेस्य सरोजिनीदेविनावधेवत्य साकुटुम्बार विप्पलगोत्रस्य नागमननावधेवत्य गिलनावधेस्य सुमन्तनावधेस्य हरिदशगोत्रस्य साधुलक्ष्मणरावनावधेस्य हरिसिद्धार्थनावधेस्य साकुटुम्बार कश्यपगोत्रोद्भवस्य अरुणनावधेस्य गायत्रीनावधेवत्य वेणुकृतिक्नावधेस्य स्वन्नाम्बिकानावधेवत्य जानकुलगोत्रस्य रावूरसत्यनारायणनावधेस्य पार्वतीनावधेवत्य जनकनीलगोत्रस्य वेङ्कटेश्वररावनावधेस्य सीतम्मनावधेवत्य साकुटुम्बार अष्टरोजमानदोजमानस्य जनकनीलगोत्रस्य चन्नाजननरसैनावधेस्य नागरत्नमनावधेवत्य श्रीनिवासरावनावधेस्य वाणीताङ्गरनावधेवत्य साकुटुम्बार
पुनकदलगोत्रस्य कुत्तूरु सत्यनारायण सूर्यनारायणनामधेयस्य रुक्मिणीनामधेयवत्याज कुटुम्बारात् वेडिबालगोत्रस्य वेङ्कटेनामधेयस्य कृष्णवेणनामधेयवत्याज कुटुम्बारात् वेडिबालगोत्रस्य अड्डगरेकृष्णनामधेयस्य माधवेनामधेयवत्याज कुटुम्बारात् ताडिबालगोत्रस्य कावूरलक्ष्मीनिरञ्जननामधेयस्य शैलजानामधेयवत्याज कुटुम्बारात् वेडिबालगोत्रस्य मण्डलवेङ्कटनामधेयस्य भाग्यलक्ष्मीनामधेयवत्याज कुटुम्बारात् भोगनोलगोत्रस्य चल्ला विष्णुवर्धननामधेयस्य वज्रानामधेयवत्याज कुटुम्बारात् महामुनिरोचगोत्रस्य देवकान्तैनामधेयस्य पुष्पावतीनामधेयवत्याज कुटुम्बारां ब्रह्मपालगोत्रस्य सत्यनारायणनामधेयस्य विजयलक्ष्मीनामधेयवत्याज कुटुम्बारां शिवगोत्रस्य पल्लवरवीनामधेयस्य श्रीपद्मावतीनामधेयवत्याज कुटुम्बारां करकपालगोत्रस्य कोत्तकुण्डकल्याण कलाधरनामधेयस्य द्रवन्दनामधेयवत्याज कुटुम्बारां ब्रह्मपालगोत्रस्य मेसालसत्यनारायणनामधेयस्य वाणीश्रीनामधेयवत्याज कुटुम्बारां पच्चनोलगोत्रस्य मन्द्रवरामरावनामधेयस्य अरुणानामधेयवत्याज कुटुम्बारां गङ्गडूरुगोत्रस्य दण्डपाडिवानुप्रकाशनामधेयस्य श्रीजनामधेयवत्याज कुटुम्बारां नागेश्वररावगोत्रस्य सन्तोषकुमार नामधेयस्य गौरीनागयकिलनामधेयवत्याज कुटुम्बारां पाण्डुरजगोत्रस्य कटेल वेङ्कटेश्वरनामधेयस्य कमलानामधेयवत्याज कुटुम्बारां त्रिगोलगोत्रस्य वेङ्कटेश्वररावनामधेयस्य चिन्मयनामधेयवत्याज कुटुम्बारां कन्नपोलगोत्रस्य मुत्यालरामकृष्णनामधेयस्य रागिणीनामधेयवत्याज कुटुम्बारां वेडिबालगोत्रस्य गोपालरावनामधेयस्य श्रीदेवीनामधेयवत्याज कुटुम्बारां पाण्डवरगोत्रस्य सायुभास्करनामधेयस्य श्रीजनामधेयवत्याज कुटुम्बारां कुप्पनेडगोत्रस्य यरमुशेट्टिरामारावनामधेयस्य पद्मानामधेयवत्याज कुटुम्बारां राजपडिगोत्रस्य शिवानामधेयस्य जलपत्रीनामधेयवत्याकारुण्यदेवकृष्णनामधेयस्य अश्रोविवादस्य मार्कण्डेयगोत्रस्य नसूयनामधेयस्य आनन्दनामधेयस्य यामिनीनामधेयवत्याज कुटुम्बारां पच्चनोलगोत्रस्य विश्वेश्वररावनामधेयस्य वरलक्ष्मीनामधेयवत्याज कुटुम्बारां उल्लोटगोत्रस्य वेङ्कटेश्वररावनामधेयस्य उमादेवीनामधेयवत्याज कुटुम्बारां कञ्चलगोत्रस्य रत्नबाबुनामधेयस्य लक्ष्मीनामधेयवत्याज कुटुम्बारां दर्शालगोत्रस्य कृष्णेनामधेयस्य नागरत्ननामधेयवत्याज कुटुम्बारां वेडिबालगोत्रस्य वेङ्कटरामरावनामधेयस्य सरोजिनीनामधेयवत्याज कुटुम्बारां कमलमाचगोत्रस्य पज्जूरसत्यनारायणनामधेयस्य अञ्जलीनामधेयवत्याज कुटुम्बारां नागलगोत्रस्य बेबीसरोजनामधेयवत्याज चन्द्रप्रदेवनामधेयस्य सुनीलनामधेयवत्याज कुटुम्बारां मिथिलगोत्रस्य केस्यामृतादनामधेयस्य बिन्दुमाधवीनामधेयवत्याज कुटुम्बारां श्रीशैलगोत्रस्य रेलजलरामारावनामधेयस्य रावित्रीनामधेयवत्याज कुटुम्बारां मिथिलगोत्रस्य कुण्डलरेवन्तनामधेयस्य रमानामधेयवत्याज कुटुम्बारां उत्तमगोत्रस्य परिडालश्रीनिवासरावनामधेयस्य गोपमनामधेयवत्याज कुटुम्बारां कुलगोत्रस्य गोमपत्ररामकृष्णनामधेयस्य विजयलक्ष्मीनामधेयवत्याज कुटुम्बारां चिट्टङ्गुलगोत्रस्य नोकलक्ष्मीनामधेयवत्या शिवपार्वतीनामधेयवत्याज कुटुम्बारां चण्डीश्वरगोत्रस्य कोटीश्वररावनामधेयस्य नागमनामधेयवत्याज कुटुम्बारां येलूरुगोत्रस्य पापूरनरसिंहरावनामधेयस्य नागमनामधेयवत्याज कुटुम्बारां मूलगोत्रस्य चेतनवेङ्कटामरेन्द्रनामधेयस्य नागश्रवन्तनामधेयवत्याज कुटुम्बारां विपरीतट्टगोत्रस्य चारुगुण्डनरेन्द्रनामधेयस्य जयरामहालक्ष्मीनामधेयवत्याज कुटुम्बारां गुण्डकुलगोत्रस्य वनमामुरलीनामधेयस्य सुजातनामधेयवत्याज कुटुम्बारां वज्रोयवासस्य विप्पलगोत्रस्य नागशैलजानामधेयवत्या मणिकण्ठदीपकनामधेयस्य कुटुम्बारां परमसुतगोत्रस्य वेङ्कटेश्वररावनामधेयस्य सुशीलनामधेयवत्याज कुटुम्बारां वेडिबालगोत्रस्य कृष्णदायनामधेयस्य दायिलहरनामधेयवत्याज कुटुम्बारां दानारगोत्रस्य येलूरु रविकान्तनामधेयस्य ममतानामधेयवत्याज कुटुम्बारां चण्डीश्वरगोत्रस्य वन्नेप्रसादनामधेयस्य ज्योतिनामधेयवत्याज कुटुम्बारां चिरकुणोलगोत्रस्य मोहनरेड्डिनामधेयस्य कुमारनामधेयवत्याज कुटुम्बारां अक्षन्द्रगोत्रस्य नागेश्वररावनामधेयस्य नागमनामधेयवत्याज कुटुम्बारां सुमनोलगोत्रस्य शङ्करनागेश्वररावनामधेयस्य कृष्णकुमारनामधेयवत्याज कुटुम्बारां वेडिबालगोत्रस्य पत्यनागेश्वररावनामधेयस्य जयजुरनामधेयवत्याज कुटुम्बारां नागलक्ष्मीनामधेयवत्याज कुटुम्बारां विपरीतगोत्रस्य चारुगुण्डवेङ्कटसुब्बारावनामधेयस्य सरस्वतीनामधेयवत्याज कुटुम्बारां विपरीतगोत्रस्य चारुगुण्डनगेशबाबनामधेयस्य नागश्रीनामधेयवत्याज कुटुम्बारां कनकपालगोत्रस्य नरसिंहरावनामधेयस्य कुलमामरामधेयवत्याज कुटुम्बारां कौडिन्यगोत्रस्य श्रीनिवासरावनामधेयस्य रमादेवीनामधेयवत्या अनिलकुमारनामधेयस्य मणिकृष्णवेणनामधेयवत्याज कुटुम्बारां कोनालगोत्रस्य वीरभद्रनामधेयस्य कृष्णायमनामधेयवत्याज कुटुम्बारां मोहनजोगोत्रस्य श्रीनिवासरावनामधेयस्य राज्यलक्ष्मीनामधेयवत्याज कुटुम्बारां पश्चिमगोत्रस्य गौरमल्लयनामधेयस्य विघ्नेश्वररावनामधेयस्य श्रीनिवासनामधेयस्य कुटुम्बारां भारद्वाजगोत्रस्य कृष्णराजनामधेयस्य नागमनामधेयवत्याज कुटुम्बारां कौशिकजगोत्रस्य सम्पत्कुमारनामधेयस्य रवलिकानामधेयवत्याज विकुमारनामधेयस्य भारद्वाजगोत्रस्य रामकोटेश्वरराजनामधेयस्य श्रीदेवीनामधेयवत्याज मन्दनामधेयस्य विपरीतगोत्रस्य मैलवरवेङ्कटेश्वररावनामधेयस्य श्रीदेवीनामधेयवत्याज कुटुम्बारां कुल्लोटगोत्रस्य कामेपल्लिवेङ्कटसुब्बारावनामधेयस्य अमरनाथनामधेयस्य प्रभावतीनामधेयवत्याज कुटुम्बारां श्रीबालगोत्रस्य दानशेट्टिवीरभद्रनामधेयस्य दुर्गाभवाननामधेयवत्याज कुटुम्बारां मधुरकोटगोत्रस्य लक्किरेड्डिनामरावनामधेयस्य वेङ्कटरामनामधेयवत्याज कुटुम्बारां रेजलगोत्रस्य भूरगुणारायणनामधेयस्य अञ्जलिनामधेयवत्याज कुटुम्बारां हरिदत्तगोत्रस्य सुशरीरश्रीनिवासधर्मनामधेयस्य श्रीराजेश्वरनामधेयवत्या महदेनामधेयवत्या कोणकञ्जगोत्रस्य जग्गेनामधेयस्य सुजातनामधेयवत्याज कुटुम्बारां कमलवाजगोत्रस्य लक्ष्मीनामधेयस्य वारेश्वरमनामधेयवत्याज कुटुम्बारां कुप्पनेलगोत्रस्य कृष्णसत्यनागेन्द्रनामधेयस्य राज्यलक्ष्मीनामधेयवत्याज कुटुम्बारां कलियालगोत्रस्य
गोपाल वेंकटनाभस्य रजनीनाभदेवत्याज कुटुम्बार पेडिपालगोत्रोद्भवस्य कालियाञ्जनेयनाभदेवस्य रमादेवनाभदेवत्याज कुटुम्बार ग्रन्थधरगोत्रस्य केतेपल्ले हरिप्रसादनाभदेवस्य जयकुमारनाभदेवत्या प्रियवदनानाभदेवत्याज कुटुम्बार पेडिपालगोत्रस्य श्रीनिवासरेड्डिनाभदेवस्य कृष्णगौडल्यारेड्डिनाभदेवत्याज कुटुम्बार नानोडगोत्रस्य कृष्णारेड्डिनाभदेवस्य पुल्लम्मनाभदेवत्याज कुटुम्बार मातङ्गगोत्रस्य पुल्लयनाभदेवस्य पुलक्ष्मीनाभदेवत्याज कुटुम्बार भूतगोलगोत्रस्य शिवशङ्करेड्डिनाभदेवस्य शिवगङ्गानाभदेवत्याज कुटुम्बार भुवनाडगोत्रस्य गोलिरघुपतिरेड्डिनाभदेवस्य दमयन्तीनाभदेवत्याज कुटुम्बार पुण्यभट्टगोत्रस्य सुब्बारावनाभदेवस्य प्रभावतीनाभदेवत्याज कुटुम्बार पेडिपालगोत्रस्य श्रीनिवासरावनाभदेवस्य पुष्पलतनाभदेवत्याज कुटुम्बार मुद्राडगोत्रस्य संगम भाग्यलक्ष्मीनाभदेवत्या वेङ्कटदेवत्याज कुटुम्बार काश्यपदगोत्रस्य गुणपत्रकुमारनाभदेवस्य रजनीनाभदेवत्याज कुटुम्बार पेडिपालगोत्रस्य वेङ्कटेश्वररावनाभदेवस्य लीलावतीनाभदेवत्याज कुटुम्बार वचनगोत्रस्य श्रीनिवासरावनाभदेवस्य इन्द्रनाभदेवत्याज कुटुम्बार कमलगोत्रस्य नवीनाभदेवस्य लक्ष्मीनाभदेवत्याज कुटुम्बार पेडिपालगोत्रस्य पिल्लनरसिंहरावनाभदेवस्य विजयलक्ष्मीनाभदेवत्याज कुटुम्बार मार्कण्डेयगोत्रस्य स्वर्गन्नागेश्वररावनाभदेवस्य भानुमतिनाभदेवत्याज कुटुम्बार रेजनगोत्रस्य रङ्गिरेड्डिनामकृष्णनाभदेवस्य सुधारणाभदेवत्याज कुटुम्बार कोणालगोत्रस्य चाबानागदेवनाभदेवस्य देदानाभदेवत्याज कुटुम्बार पुराधरगोत्रस्य चिद्विरागदेवनाभदेवस्य लीलमानाभदेवत्याज कुटुम्बार मित्रगोत्रस्य सर्वेश्वररावनाभदेवस्य मल्लेश्वरनाभदेवत्याज कुटुम्बार पेडिपालगोत्रस्य रामारावनाभदेवस्य पद्मावतीनाभदेवत्याज कुटुम्बार पुलोटगोत्रस्य दोब्बलरामारावनाभदेवस्य पद्मावतीनाभदेवत्याज कुटुम्बार उप्पलगोत्रस्य दुर्गम्बापारावनाभदेवस्य विजयलक्ष्मीनाभदेवत्याज कुटुम्बार उदायन ब्रह्मजगोत्रस्य पुल्लयाजरनाभदेवस्य पद्मावतीनाभदेवत्याज कुटुम्बार अवर्णतगोत्रस्य रावुटराम्बावनाभदेवस्य कल्याणीनाभदेवत्याज कुटुम्बार पालवलगोत्रस्य वेङ्कटरावनाभदेवस्य पद्मजनाभदेवत्याज कुटुम्बार कानन्द्रगोत्रस्य नागेन्द्रमनाभदेवस्य कृष्णयनाभदेवस्य वेङ्कटेश्वरमनाभदेवत्याज कुटुम्बार काशीगोत्रस्य रामय्यनाभदेवस्य इन्द्रनाभदेवत्याज कुटुम्बार नीलकण्ठगोत्रस्य कृष्णारावनाभदेवस्य वेङ्कटनरसिंहनाभदेवत्याज कुटुम्बार कन्नपोलगोत्रस्य मुत्यालरामप्रसादनाभदेवस्य राज्यलक्ष्मीनाभदेवस्य विनलगोत्रस्य शिवारेड्डिनाभदेवस्य वेङ्कटलक्ष्मीनाभदेवस्य कावडगोत्रस्य चौरवावनाभदेवस्य रोप्रानाभदेवस्य कन्नपोलगोत्रस्य मुत्यालश्रीनिवासरावनाभदेवस्य रमादेवीनाभदेवस्य चट्नेलगोत्रस्य रामबाबुनाभदेवस्य पूजारनाभदेवस्य माजान्तगोत्रस्य वेणुगोपालकृष्णनाभदेवस्य नागवरनाभदेवस्य पुलोटगोत्रस्य वेङ्कटरमणनाभदेवस्य प्रसन्नलक्ष्मीनाभदेवस्य पुलोटगोत्रस्य रामचट्टश्रीनिवासरावनाभदेवस्य ललितकुमारनाभदेवस्य पच्चनलगोत्रस्य कृष्णारावनाभदेवस्य स्वरूपारायणाभदेवत्या काकदारगोत्रस्य रामबाबुनाभदेवस्य वसन्तनाभदेवस्य चिरकनलगोत्रस्य सत्यनारायणनाभदेवस्य लक्ष्मीराज्यमनाभदेवस्य मुदमनलगोत्रस्य नागेश्वररावनाभदेवस्य उषारायणनाभदेवस्य चन्द्रनलगोत्रस्य वेङ्कटसत्यनारायणनाभदेवस्य कृष्णवेणनाभदेवस्य मुदनलगोत्रस्य वेङ्कटेश्वररावनाभदेवस्य पुष्पावतीनाभदेवस्य वेदनलगोत्रस्य मुरळीमोहनरेड्डिनाभदेवस्य वेणुलगोत्रस्य दुर्गानाथनाभदेवस्य भारतानाभदेवस्य आर्यगोपुरगोत्रस्य वेङ्कय्यनाभदेवस्य कोटेश्वरमनाभदेवत्याज कुटुम्बार वीरेन्द्रगोत्रस्य नागेश्वररावनाभदेवस्य भद्रमनाभदेवस्य वीरेन्द्रगोत्रस्य कृष्णानाभदेवस्य वरलक्ष्मीनाभदेवत्याज कुटुम्बार कोलकुलगोत्रस्य मधुसूदनरावनाभदेवस्य लक्ष्मीनाभदेवत्याज कुटुम्बार चन्द्रकुलगोत्रस्य कटकनरसिंहरावनाभदेवस्य धनलक्ष्मीनाभदेवत्याज कुटुम्बार कोणालगोत्रस्य श्रीनिवासरावनाभदेवस्य पुन्नमनाभदेवत्याज कुटुम्बार कन्यलगोत्रस्य श्रीनिवासरावनाभदेवस्य लक्ष्मीनाभदेवस्य नकुलगोत्रस्य नागिरेड्डिनाभदेवस्य शकुन्तलाभदेवस्य कोटकुलगोत्रस्य वेङ्कटेश्वररेड्डिनाभदेवस्य श्रीसरज्योतिनाभदेवस्य कञ्चलगोत्रस्य वेङ्कटेश्वररावनाभदेवस्य कृष्णचैतन्यनाभदेवस्य पद्मनीलगोत्रस्य चिट्टिरमेशनाभदेवस्य नागमनाभदेवस्य कमलवासगोत्रस्य शिवकृष्णानाभदेवस्य वेङ्कटकृष्णवीरनाभदेवस्य विपुलसट्टगोत्रस्य सतीशनाभदेवस्य श्रीदेवीनाभदेवस्य बिजुनगरगोत्रस्य कुल्लामृडकृष्णनाभदेवस्य देवतेनाभदेवस्य पवनीलगोत्रस्य नागेश्वररावनाभदेवस्य मौनिकानाभदेवस्य पेडिपालगोत्रस्य राजेश्वरनाभदेवस्य महामहेश्वररावनाभदेवस्य गुट्टिनलगोत्रस्य जानारेड्डिनाभदेवस्य आदिलक्ष्मीनाभदेवस्य विप्पलगोत्रस्य वेङ्कटनारायणनाभदेवस्य दुर्गाभवानाभदेवस्य वीरङ्गगोत्रस्य राविसन्देवनाभदेवस्य रङ्गेशनाभदेवस्य पौडिनीलगोत्रस्य बुलजवाडिनागेश्वररावनाभदेवस्य मौनिकानाभदेवस्य भोगञ्जगोत्रस्य श्रीनिवासरावनाभदेवस्य रजनीनाभदेवस्य दब्बवरगोत्रस्य लक्ष्मीनारायणनाभदेवस्य राणीनाभदेवस्य जनकलगोत्रस्य लक्ष्मीनाभदेवस्य लक्ष्मीनाभदेवस्य पेडिपालगोत्रस्य वररानागकृष्णनाभदेवस्य अखिलानाभदेवस्य जनकपालगोत्रस्य श्रीनिवासरावनाभदेवस्य उषारायणनाभदेवस्य नीरेन्द्रगोत्रस्य जानारेड्डिनाभदेवस्य राजेश्वरनाभदेवस्य नीरेन्द्रगोत्रस्य सीतारामरेड्डिनाभदेवस्य पार्वतीनाभदेवस्य यशोजपानस्य पेडिपालगोत्रस्य श्रीहरिनाभदेवस्य नवराजनाभदेवस्य कलकट्टगोत्रस्य मुक्करकृष्णारेड्डिनाभदेवस्य शिवारेड्डिनाभदेवस्य वेङ्कटरामनाभदेवस्य श्रीदत्तगोत्रस्य वाजाजगन्नाथरावनाभदेवस्य पद्मावतीनाभदेवस्य कलकट्टगोत्रस्य मुक्करकुमारेड्डिनाभदेवस्य लक्ष्मीनरसिंहनाभदेवस्य कमलवासगोत्रस्य श्रीनिवासरावनाभदेवस्य अनुषानाभदेवस्य पेडिपालगोत्रस्य मधुसूदनरेड्डिनाभदेवस्य सौजन्यनाभदेवस्य पद्मावतगोत्रस्य गुगुलोदहरिनाभदेवस्य इन्द्रनाभदेवस्य दिल्लनगोत्रस्य नागराजनाभदेवस्य नागवसन्तलक्ष्मीनाभदेवस्य मुगनलगोत्रस्य कामसानसावित्रिनाभदेवस्य राजशेखरनाभदेवस्य सुनीतनाभदेवस्य
मुकुलोत्रोद्भवस्य कामधान्यानुविरटिनामधेयस्य अनन्तमनामधेयस्य अश्रोजमानस्य गङ्गाधरगोत्रस्य सुदर्शननामधेयस्य कुमारनामधेयस्य जयजलगोत्रस्य पुल्लयनामधेयस्य रायम्मनामधेयस्य पुट्नारगोत्रस्य रामरेड्डिनामधेयस्य अन्नपूर्णनामधेयस्य जागुडुम्बार धरणागरगोत्रस्य श्रीनिवासरावनामधेयस्य विजयलक्ष्मीनामधेयस्य केवलगोत्रस्य रामभावनामधेयस्य रूपम्मनामधेयस्य अश्रोजमानदोजमानस्य रगरेगलगोत्रस्य यरमलसत्यनारायण रेड्डिनामधेयस्य अच्चम्मनामधेयस्य कमलनामगोत्रस्य वधूधरनामधेयस्य धनमनामधेयस्य अक्षन्द्रगोत्रस्य द्रिसभाञ्जनेयनामधेयस्य सुधारनामधेयस्य पैडिबालगोत्रस्य नरसिंहरावनामधेयस्य कृष्णकुमारनामधेयस्य अश्रोजवादस्य कमलनामगोत्रस्य चन्द्रशेखररावनामधेयस्य सौजन्यनामधेयस्य जागुडुम्बारां कौण्डिन्यगोत्रस्य वेमुलकोण्ड शिवरामकृष्णनामधेयस्य दिव्यानामधेयस्य यशवन्तनामधेयस्य चित्रपटगोत्रस्य वेङ्कटश्रीनिवासरावनामधेयस्य लक्ष्मीवसुन्धरादेवनामधेयस्य कमलनामगोत्रस्य गोपीनामधेयस्य सुराजनामधेयस्य जागुडुम्बारां चण्डोलगोत्रस्य श्रीधर वेङ्कटनारायणनामधेयस्य उमानामधेयस्य देवनेनगोत्रस्य कृष्णानामधेयस्य प्रभावदेनामधेयस्य जागुडुम्बारां पचनलोगोत्रस्य मन्द्रपुजयचक्ररावनामधेयस्य शेषकुमारनामधेयस्य उलोटगोत्रस्य श्रीनिवासरावनामधेयस्य इन्द्राज्योतिनामधेयस्य जागुडुम्बारां शिवगोत्रस्य रामनामधेयस्य अन्नपूर्णनामधेयस्य जयललितगोत्रस्य गोपालकृष्णनामधेयस्य स्वप्नानामधेयस्य रगरेगलगोत्रस्य रङ्गमनामधेयस्य शिवारेड्डिनामधेयस्य अश्रोजमानस्य वल्लभगोत्रस्य तल्लपाडि वेङ्कटेश्वररावनामधेयस्य वङ्गमनामधेयस्य चन्नैलगोत्रस्य चन्नकेशवरनामधेयस्य ज्योतिनामधेयस्य कमलमाजगोत्रस्य सूर्यनामधेयस्य ऋतमनामधेयस्य जागुडुम्बारां नकुलगोत्रस्य जोगुरुनामधेयस्य रङ्गवैनामधेयस्य मिथुनगोत्रस्य कोल्ला हेमन्तकुमारनामधेयस्य विजयलक्ष्मीनामधेयस्य सानकब्रह्मरजगोत्रस्य गोविन्दमनामधेयस्य विजयमोहननामधेयस्य तृतीयनामधेयस्य पगडिबलगोत्रस्य रामोजीरावनामधेयस्य लक्ष्मीनामधेयस्य पगडिबलगोत्रस्य पद्मावतीनामधेयस्य श्रीधरनामधेयस्य अंजलिनामधेयस्य सुदर्शनगोत्रस्य हेमन्तनामधेयस्य महेश्वरीनामधेयस्य अश्रोजवारस्य वधूनलगोत्रस्य नवीननामधेयस्य रूपावतीनामधेयस्य जागुडुम्बारां ऐनोलगोत्रस्य वेङ्कटेश्वररावनामधेयस्य सुनीलकुमारनामधेयस्य मौलिकानामधेयस्य जागुडुम्बारां उल्लोटगोत्रस्य वेङ्कटरावनामधेयस्य सौजन्यनामधेयस्य जागुडुम्बारां कमलवाजगोत्रस्य राघुलवेङ्कटेश्वरनामधेयस्य त्रिविधमनामधेयस्य जागुडुम्बारां जानूरगोत्रस्य नरसिंहरावनामधेयस्य प्रचोदनामधेयस्य जागुडुम्बारां निर्मालगोत्रस्य किशोरनामधेयस्य श्रीलक्ष्मीनामधेयस्य जागुडुम्बारां उल्लोटगोत्रस्य तिलकमशक्ति श्रीनिवासरावनामधेयस्य नवाकोटेश्वरनामधेयस्य जागुडुम्बारां पेडिबालगोत्रस्य किशोरनामधेयस्य अनुराधनामधेयस्य जागुडुम्बारां शेवलगोत्रस्य राजेन्द्रनामधेयस्य सुमलतनामधेयस्य जागुडुम्बारां पेडिबालगोत्रस्य गादिवेङ्कटेश्वररावनामधेयस्य अरुणकुमारनामधेयस्य जागुडुम्बारां पेडिबालगोत्रस्य एलिकानन्दवरलक्ष्मीनामधेयस्य मणिकण्ठनामधेयस्य जागुडुम्बारां दूजपालगोत्रस्य दासर वेङ्कटेश्वररावनामधेयस्य कोटेश्वरमनामधेयस्य नागेश्वररावनामधेयस्य उमानामधेयस्य वसन्तलक्ष्मीनामधेयस्य क्षेमस्थैर्यधैर्य विजयावहायोरोग्य ऐश्वर्याभि मनाभीष्टावलसिद्ध्यर्थ नित्यकल्याणमहोत्सवाङ्गत्वेन श्री भ्रमराम्बिकासमेत रामलिङ्गेश्वरस्वामिदेवत शान्तिकल्याणमहोत्सवाङ्गत्वेन आधो निर्विघ्नेन परिसमाप्त्यर्थ श्री महागणाधिपतिपूजाञ्च करिष्ये यक्षयाय जन्मदा भोजने यथाजरः शुद्धोदकस्नानं दुर्पयामि स्नानानन्तरम् इति वस्त्राद्धं बिल्वदलां दुर्पयामि इति वस्त्राद्धं बिल्वदलां दुर्पयामि यज्ञोपवेदाद्धं नमस्कारं दुर्पयामि साक्षात् ॐ गं वं शुभगाय नमः गं वं कपिलाय नमः गं वं गजकन्यकाय नमः गं वं लम्बोदराय नमः गं वं विकटाय नमः गं वं यज्ञराजाय नमः गं वं धूमकेतवे नमः गं वं धनाध्यक्षाय नमः गं वं बालचन्द्राय नमः गं वं गजाननाय नमः गं वं वक्रतुण्डाय नमः गं वं शूर्पकर्णाय नमः गं वं हेरम्बाय नमः गं वं स्कन्दपूर्वजाय नमः गं वं सर्वसिद्धप्रदायकाय नमः इत्यादिकं नानाविधपरिमलपत्रपुष्पपूजां समर्पयामि नमस्कारं समर्पयामि साक्षात् धूममाग्रापयामि देवं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं कच्चोरफलान् निवेदयामि नमस्कारं समर्पयामि मण्डपे सिंहासने दिव्यकल्याणमहोत्सवाङ्गत्वेन विवाहलीलानुभवतीत्यत् श्री भ्रमराम्बिकासमेत रामलिङ्गेश्वरस्वामी महोर्जो श्रीरामलिङ्गेश्वरस्वामी सिंहासनारोप्य अक्षतारोपणं विज्ञाप्य महोत्सवं विज्ञाप्य श्री रामलिङ्गेश्वरस्वामी पादप्रक्षाళ్యాజమ్య ప్రాణానాయమ్య అదిగోని చక్కగా రామలింగేశ్వర స్వామి వారికి పాద ప్రక్షాళన అనేటువంటి కార్యక్రమం చేస్తున్నారండి. सहस्रमूर्तये सहस्रपादाक्षे शिरोरुवाहवे सहस्रनाम्ने पुरुषाय सहस्रकोणे युगधारिणे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय
त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः। चलो विवाहलेला विनोदार्थ रक्षासूत्रसमर्पणं करिष्ये इत्युक्त्वा रक्षासूत्रमानेय क्षीरेण प्रक्षाल्य ओं रक्षासूत्रादिदेवताभ्यो नमो नमः। क्षीरेण प्रक्षाल्य तण्डुलपूर्णपात्रयो पर्यष्टबद्धकायां विन्यस्य तस्मिन् शिवबीजं लिखित्वा रक्षासूत्रादिदेवताभ्यो नमस्कारं समर्पयामि। అదిగోని చక్కగా స్వామివారికి రక్షాబంధనాన్ని సమర్పిస్తున్నారండి. ఏ జపజేభ్యో నమో నమః విశ్వేత్తాదేహ జపనేజో ప్రవాచ్యాయ జగత్తమగవన్నంద్రదం వదే పారమదం యత్వరజం మృదం స్వరభాయ ఋషివందవే తత్వరుజాయ విద్మహే మహాదేవాయ ధీమహి తన్నారుద్ర ప్రచోదయాత్। रक्षासूत्रसमर्पय य ब्रह्म ब्रह्मण इति जपते य ब्रह्म ब्रह्मण उच्यमानः प्राणेश्वरः कृत्यवादः विनागे ईशानो देवधर आयत्तदात तस्मै शिरोमे हविजाकृतेन विप्राजमान सुरजास्तेजोजम धर्मरयत्यागाद आगात्तामत्य ब्रह्मयोनिकं विरोवं दम ब्रह्मणान स्वातस्मात् नित्यकर्मानुष्ठान योग्यतावरसत्यर्थं सौवर्ण यज्ञोपवेतधारणं करिष्ये। ओं रक्षा ओं त्रे यज्ञोपवेतदेवताभ्यो नमो नमः। ध्यायामि ध्यानं समर्पयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि आसनं समर्पयामि पादयो पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि नैवेद्यं खज्जूर में मिल जलनम ओं भवष्टुवः ओं दस्ताभिर्वरेण्यं भर्गो देवस्य देवः धियो यो न प्रचोदयात् नमस्कारं समर्पयामि। अदिवण चक्र नूतन यज्ञेन निरतान् ब्राह्मणायायुः भस्मदक्षिण फलदाम्बूलादकं दत्त्वा श्री रामलिङ्गेश्वरस्वामिदेवतः प्रवराम्बिका ऋणेत्तमतिरेषां विज्ञाप्य सौरतरं भवेदन् मन्त्रवतोपरात् प्रवृणीयादो श्री रामलिङ्गेश्वरस्वामिदेवतः प्रवराम्बिका ऋणेत्वा प्रवराम्बिका श्री रामलिङ्गेश्वरस्वामि ऋणेत्वा पशुक्मन्देहत्वाभ्यां मन्त्राभ्यां बहुमन्त्रय अनलक्षण हृदवस्तन्दवन्दाय पुस्तकाय यन्त्यनेवरेयं समर्यव संभगोलो नोरणेयत्वञ्जे स्वस्त्यगं स्वयमस्त्वदेव हरिद्रा कुङ्कुम फलदाम्बूलादकं पुरस्कृत्य ఎవరయ్యా ఆ ఐదుగురు ఋషులు అంటే ఎవరంటే నిర్గుణ నిరంజన నిర్వికల్ప నిరామయ నిరాఖ్యాత పరమజవజ గోత్రస్య అయ్యా ఈయన గోత్రం పరమజవ గోత్రం అని చెప్తున్నారు. పరమజవజ గోత్రస్య పరమజవధర్మనో నప్త్రే ఇంకేం చెప్తున్నారండి ఈయన యొక్క ముత్తాత గారి పేరు పరమశివుడు అని చెప్తున్నారు. మళ్ళీ పట్టుకోండి చతుష్టాగరపర్యం ప్రవరాన్విద పరమజవజ గోత్రస్య తీసేయండి. మళ్ళీ చెప్తున్నారండి ఏం చెప్తున్నారంటే తాతగారి పేరు సదాశివశర్మణ పౌత్రాయ సదాశివుడు. తాతగారి పేరు ఏంటండి సదాశివుడు. మళ్ళీ పట్టుకోండి చతుష్టాగరపర్యంతం గోబ్రాహ్మణే భ్రష్టవం భవద నిర్గుణ నిరంజన నిర్వికల్ప నిరామయ నిరాఖ్యాత పంచారుజాయ ప్రవరాన్విద పరమజవజ గోత్రస్య మహానటేశ్వర శర్మణ పుత్రాయ. ఈ తండ్రి గారి పేరు మహానటేశ్వరుడు. మళ్ళీ పట్టుకోండి చతుష్యాగరవర్యంతం గోబ్రాహ్మణ భ్రష్టవం భవద నిర్గుణ నిరంజన నిర్వికల్ప నిరామయ నిరాఖ్యాత పంచారుజాయ ప్రవరాన్విద పరమజవజ గోత్రోద్భవాయ శ్రీ రామలింగేశ్వర స్వామి శర్మణేవధాయ. ఇంకపోతే ఇక్కడ కూర్చున్నటువంటి పెళ్లి కుమారుడు యొక్క పేరు ఏం పేరు చెప్తున్నారండి రామలింగేశ్వర స్వామి అని చెప్తున్నారు. ఇప్పుడు మళ్ళీ పట్టుకోండి కాశ్యవావస్థార నైద్రవ త్రయారుజాయ ప్రవరాన్విద కాశ్యవద గోత్రోద్భవస్య. అమ్మవారి యొక్క గోత్రం కాశ్యవద గోత్రము. అమ్మవారి యొక్క ఋషీశ్వరుడు కాశ్యవావస్థార నైద్రువ అనేటువంటి ముగ్గురు ఋషులు కలిగి ఆవిడ యొక్క ముత్తాత గారి పేరు మహామేరోన్నత్రే మహామేరుడు. మళ్ళీ కాశ్యవావస్థార నైద్రవత్రయారుజాయ ప్రవరాన్విద కాశ్యవద గోత్రోద్భవస్య
తాతగారి పేరు మందరాజల శర్మన పౌత్రే. మళ్ళీ పట్టుకోండి. చతుష్యాగరవర్యంతం గోబ్రాహ్మణే భృష్టవంగవద కాశ్యపావస్థాన నైద్రవత్రయారుజాయ ప్రబలాన్వద కాశ్యపద గోత్రోద్భవస్యే హిమాచల శర్మణ పుత్రే కాశ్యపావస్థాన నైద్రవత్రయారుజాయ ప్రబలాన్వద కాశ్యపద గోత్రోద్భవే శ్రీ ప్రబలాంబికా నామ్నే కన్యా రుణేమహే రుణేత్వం దాస్యామేద దాదాభూయాదు. శ్రీ ప్రబలాంబికా సమేత రామలింగేశ్వర స్వామి దివ్య శాంతి కళ్యాణ మహోత్సవాంగత్వేన శ్రీమతః కాశ్యపద గోత్రోద్భవస్య హిమాచల శర్మణ పుత్ర్యా శ్రీ ప్రబలాంబిక దివ్య కళ్యాణ మహోత్సవాంగత్వేన సకల విఘ్నోపశాంతిద్వారా రక్షాసూత్రమర్పణం కరిష్యే ఇత్యుక్త్వా రక్షాసూత్రమానేయ క్షీరేణ వృక్షాయ తండూలపూర్ణపాత్రయ పరిష్టవద్భగాయాం విన్యస్య తస్మిన్ దేవే వేజయం లగేత్వే. దాని మీద రాయండి. ఓం ఓం ఐం హ్రీం శ్రీం. రక్షా అక్షరం వేయండి. రక్షాబంధన దేవతాభ్యో నమో నమః. నమస్కారం సమర్పయామి. ధ్యాయామి ధ్యానం వాహనం మాదనం వృత్తకం మహాదనం బాధ్యయామి. ఓం బృహస్పత్యనక్షత్ర ప్రధరత్తరష్టయో దృష్టభాజస్తవదవక్రవేర చంద్రష్టోవేర పంచదశేర మధ్యమదం వాదేర సగరేణ రక్షే. ఇది రక్షాబంధన మహోత్సవ మహోత్సవస్తు. నక్షత్రమాశ్చర్య రాష్ట్ర ప్రజాచార్య సంజయమాద్యోష అవజత కర్మ కరిష్యే మయి మహో మయ్యస మయేంద్రియం వేర్య అపావరస్ప్రస్య కోట్యాప్యామృతవిహ్య హన్మయేరణయావః ప్రాహోత్తర్యాభిమంత్ర్య అరహరణయ ఆవాగాత్యచ్చ సగం త్రిజ పైదాదేజరాజ త్వమ్మేహ ప్రియం ప్రజారే కుర్వతే పదవదోర శ్రీమత్సదాశివాయ భగవతే సంపాద్య ఉమాపదే విశ్వరూప భవ్యంగాదురందర ఇదం పాద్యం భవానేశ దానగమ్యతనాదర పాదయో పాద్యం దర్పయామి అర్ఘ్యణామర్ఘ్య గురోపాంతమనంతఫలదాయక అర్ఘ్యం దాస్యామి దేవేశ గృహాణ కరుణానిధి విశేషార్ఘ్యం దర్పయామి అనిమాధవే గుణాచార మహాయోగేంద్ర సాధక అవన్నాదే పదేశాజ గృహాణాజమనీయకం ఆజమనీయం దర్పయామి వసవస్తావరస్తాదవజన్యంత గాయత్రేణ ఛందస రుద్రాస్వాదక్షిణద విజన్యంత జ్యేష్ఠవేరాజందస ఆదిత్యజ పశ్చాద విజన్యంత జాగదేన ఛందస విశ్వేత్వ దేవా ఉత్తరధో విజన్యంత్వ అష్టభేరాజందస బృహస్పతిస్వ వరిష్ఠ దవజన్యంత పాంతేన ఛందస యమారుద్రాయ స్థిరధన్వనే గిరః క్షిప్రే జవే దేవాయ స్వదామ్నే ఆషాఢాయ సహవానాయ మేఢుజే దిక్మాయదాయ భరత తృణోదరే ఆభరణాని వాసాంసే గోవోః హిరణ్యాదికం బలం కృత్వే. ఇమం మన స్వామి శాంతి కళ్యాణ మహోత్సవ కాలమందు వినగడప వాస్తవ్యులు ఏంటి పేరండి? ఉప్పు ఉప్పు కృష్ణమూర్తి గారి దంపతులు స్వామివారికి అమ్మవారికి నమస్కరించి నూతన పదవర్గద్వయం సమర్పించరే. ఇది తీసుకుని ఆ పాదాల దగ్గర పెట్టి పక్కన పెట్టండి. అది పక్కన పెట్టి ఓం త్రే విద్యాయ ఓం త్రే విద్యాయ దోదే దోదే బ్రహ్మణాదేత్తరదే తమ్మా ప్రియం ప్రజారే కుర్వదే పదవదోరే ఆవాహకాయజావచ్చద సగం సృజాపయసాదే దజాయ తమ్మా ప్రియం ప్రజారే కుర్వదే పదవదోరే అమృతోపస్తరణ భజత్వా భోదనం దత్వా విరాజమ్య యన్మదన మదవ్యమదమదవర్గ నివేదన చక్రన్మందేన దిష్టోష్ణే యన్మదన మదవ్యం పరమాన్నాద్యం వీర్యం తేన మదనో మదవ్యేన పరమాన్నాదేన వీర్యేన పరమాన్నాదో మదవ్యోధానే అమృతావధానమదే యత్యుత్తరాబోధనం దత్వా అర్ఘ్యం దత్వా ఆచమనవాక్తస్థో జగర విరాజమనం దత్యాయ గౌరేత్యుక్త గౌరజే ఇత్యజాభిమంత్రియ గౌరతిగ ప్రాహోత్తరీయాభిమంత్రియ గౌ
गौरस्य महतपात्मारमात्मारञ्जः यज्ञावत्तदा मिथ्यवागं सोक्त्वा यज्ञावत्तदा यज्ञस्य वृद्धमनरद्धावजरे कुर्ववज्रोः मनुष्याय भूयाजं गौद्धेन भाव्या माता रुद्राणः दुहितावचो नागस्प्रदादित्यान् ममृतस्य नाभः प्रणवोऽयं जगदधे जनाय माघ मनाघ मदतं वदिष्टे विवतोदकं नृणायन्यन्द वामस्त्रदः त्रिक्तपन्नं भूतमये महाभूताय प्रदर्शयेत् भूत शोभोत साविर तन्माख्याय तन्मधेदेय तन्मवोत्यन्त ओं कल्पयते इत्युक्ते शिवप्रेदे भूयात् तदा धातानेकदिव्यावतारस्य आधिमत्यान्तरैतस्य सकलभुवनदं रक्षणमयक्षर दृष्टस्तदे स्थिरोदारदं महारानुग्रहकारक निर्गुणनिरञ्जन निर्विकल्पनिरामय निराख्यात पञ्चारुजाय प्रवरान्वित परमदेवतगोत्रस्य रामलिङ्गेश्वरस्वामी श्री प्रवराम्बिक कन्यादानमहङ्करिष्ये कन्या कनकदम्बन्न कनकाभरणयुत दास्यावयम्बवे दुभ्यं शिवलोके जगाजय कन्यवे सर्वदा भूयात् कन्यवे देवे पारस्वय कन्यवे पर्वतो भूयात् तत्तारं मोक्षमाप्नुयात् विश्वम्बर पञ्चभूतदाक्षिण्य सर्वदेवत कन्याभिमां प्रदस्यामि भक्तारं दारुणो वै काश्यपावस्तार नैत्रवत्रयारुजेय प्रवरान्वित काश्यपदगोत्रोद्भवस्य महामेरोन्हत्रे मन्दराजलस्तिर्मनःपौत्रे हिमाचलस्तिर्मनःपुत्रे काश्यपदगोत्रोद्भवात् श्री प्रवराम्बिका नाम्नीं कन्या निर्गुण निरञ्जन निर्विकल्प निरामय निराख्यात पञ्चारुजेय प्रवरान्वित परमदेवतगोत्रस्य परमदेवधर्मनोन्हत्रे सदाशिवस्तिर्मनःपौत्राय महानडेश्वरस्तिर्मनःपुत्राय परमदेवतगोत्रोद्भवस्य श्री रामलिङ्गेश्वरस्वामी शर्मणे वराय अस्तु बाहुभ्य उष्णोस्तभ्य प्रतिगृह्णामि प्रतिगुण्यामि అలా పట్టుకోండి ఓం లక్ష్మీ సంవిద విగ్రహోపజ హరిబ్రహ్మ జగత్కారణో దేవేద ఉతవాహన పుత్రోభిష్టుకోణేశ పవనశ్చ కన్నరపదే రుద్రో దిక్పాలక శ్రీ ప్రవరాంబికాదమేద రామలింగేశ్వర స్వామి నిర్వాహతమయే కుర్వంతు వాం మంగళం శుభముహూర్తస్తావధాన శుభలక్ష్మణస్తావధాన లక్ష్మీనారాయణస్తావధాన లక్ష్మీ సర్వజగత్రైకదా सुभदा भुवमस्तजे भारते छाया सूर्यवध सुलोवदय स्वाहा स्वारोन्दते देवे वारुणकन्यका वरदद हल्यायनो यायवदे श्री प्रवराम्बिकादमेद रामलिङ्गेश्वरस्वामी विवाहनमये कुर्वन्तु वां मङ्गलं शुभमुहूर्तस्तावधारे सुमुहूर्ते सावधारे लक्ष्मीनारायण सावधारे विश्वामित्रावतिष्ठहोता गौतम सुखव्यापाङ्करो भार्गव भारद्वाजमरेये कन्यबलभाबालस्तोकम्भोत्तो मार्कण्डेयवण्डनार्धमुख द्वाविदेवऋषयोगेश्वर श्री प्रवराम्बिकादमेद रामलिङ्गेश्वर स्वामी निर्वाहतमये कुर्वन्तु वां मङ्गल शुभमुहूर्तस्तावधारे सुलग्ने सावधारे लक्ष्मीनारायण सावधारे श्री रामेश्वर दुःखानाथपतितो श्री कुम्भकोणेश्वर केदारेश्वर महाबलेश्वर सबो श्री शैलमल्लेश्वर मायूरेश्वर वृद्धहिरणलय मुक्तेश्वर श्री गौरीसमयोर्विवाहतमये कुर्वन्तु वां मङ्गलं शुभमुहूर्तस्तावधार शुभलग्नस्तावधार लक्ष्मीनारायण सावधार भूतेज परमेश्वर पदपदे भोजवर्यं नङ्गरः करलेन्ये कलानिधे कलामौले गुणाम्भोरधे वामाङ्गे हिमत्करदुतां गङ्गां कवत्ते वृतः कल्याणोत्सव सदप्तवरदां कुर्वन्तु वां मङ्गलं शुभमुहूर्तस्तावधान शुभलग्नस्तावधान लक्ष्मीनारायणस्तावधान ईशाद्धाङ्गनिवासने पदपदेरानन्दसम्पत्तिने कल्याणे गिरिनायक प्रियसुता गौरे भवानी शिव श्री पंचाक्षरमन्त्रपाठनरत कात्यायने पार्वते कल्याणोत्सव सदप्तवरदां कुर्वन्तु वां मङ्गलं शुभमुहूर्तस्तावधान शुभलग्नस्तावधान लक्ष्मीनारायणस्तावधान
रत्नालंकृत हेमलन्मद तदत्कल्याणसम्बद्धने शैलमसोच्यतराजराजद पुरन्दरन्देश्वर वीणावाच्यविशारद पदपदे कम्बेजगण्डेश्वरः कल्याणोत्सव तिरप्तवरदां कुर्वन्तो वां मङ्गलं शुभहात्तस्तावधान शुभलक्ष्मणस्तावधान लक्ष्मीनारायण सावधान कण्डलपूर्णपात्रया पर्यष्टबद्धकायां विन्यस्य तस्मेन् सौभाग्यमेयं लगेत्व ओम ऐं कयेयेल ह्रीं क्लीं क्लीं हसकलिका हसकलिका कलिका ह्रीं सौं सकल ह्रीं दांडे बेटे मांगल्यदेवताभ्यो नमो नमः ध्यायामे ध्यानं वाहनं मादनं नवरत्नगर्भादनं पाद्यमार्ग्यं दुग्धादकस्नानं वस्त्रं धूपं देवं नैवेद्यं ताम्बूलं नीराञ्जनं नमस्कारं समर्पयामि सूत्राभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते स्तरुद्ररूपे